हरि ओं शुभमस्तु श्री महागणाधिपतये नमः श्रीगुरुभ्यो नमः हरि ओं ओं एवैनमेवैवैनं देवता देवतैनमेवैवैनं देवता एनं देवता देवतैनमेनं देवतेज्यमानेज्यमाना देवतैनमेनं देवतेज्यमाना देवतेज्यमानेज्यमाना देवता देवतेज्यमाना भूत्यै भूत्या युज्यमाना देवता देवतेज्यमाना भूत्यै युज्यमाना भूत्यै भूत्या युज्यमानेज्यमाना भूत्या इन्धे इन्धे भूत्या युज्यमानेज्यमाना भूत्या इन्धे भूत्या इन्ध इन्धे भूत्यै भूत्या इन्धे वसेयान् वसेयानिन्धे भूत्यै भूत्या इन्धे वसेयान् इन्धे वसेयान् वसेयानिन्द इन्धे वसेयान् भवति भवति वसेयानिन्द इन्धे वसेयान् भवति वसेयान् भवति भवति वसेयान् वसेयान् भवति संवत्सरस्य संवत्सरस्य भवति वसेयान् वसेयान् भवति संवत्सरस्य भवति संवत्सरस्य संवत्सरस्य भवति भवति संवत्सरस्य परस्तात् परस्तात् संवत्सरस्य भवति भवति संवत्सरस्य परस्तात् संवत्सरस्य परस्तात् परस्तात् संवत्सरस्य संवत्सरस्य परस्तात् अग्नये अग्नये परस्तात् संवत्सरस्य संवत्सरस्य परस्तात् अग्नये संवत्सरस्येते संवत्सरस्य परस्तादग्नये अग्नये परस्तात् परस्तादग्नये व्रतवदये व्रतवदये अग्नये परस्तात् परस्तादग्नये व्रतवदये अग्नये व्रतवदये व्रतवदये अग्नये अग्नये व्रतवदये पुरोडाशं पुरोडाशं व्रतवदये अग्नये अग्नये व्रतवदये पुरोडाशं व्रतवदये पुरोडाशं पुरोडाशं व्रतवदये व्रतवदये पुरोडाशमष्टकपालमष्टकपालं पुरोडाशं व्रतवदये व्रतवदये पुरोडाशमष्टकपालं व्रतपतयत व्रतपतये पुरोडाशमष्टकपालमष्टकपालं पुरोडाशं पुरोडाशमष्टकपालं निर्निरष्टकपालं पुरोडाशं पुरोडाशमष्टकपालन्निः अष्टकपालं निर्निरष्टकपालमष्टकपालं निर्वपेद्वपेन्निरष्टकपालमष्टकपालं निर्वपेत् अष्टकपालमित्यष्टकपालं निर्वपेद्वपेन्निर्वपेत् संवत्सरकं संवत्सरं वपेन्निर्वपेत् संवत्सरं वपेत् संवत्सरकं संवत्सरं वपेद्वपेत् संवत्सरमेवैव संवत्सरं वपेद्वपेत् संवत्सरमेव संवत्सरमेवैव संवत्सरकं संवत्सरमेवैनमेनमेव संवत्सरकं संवत्सरमेवैनं संवत्सरमिति संवत्सरम् एवैनमेनमेवैवैनं वृत्रं वृत्रमेनमेवैवैनं वृत्रं एनं वृत्रं वृत्रमेनमेनं वृत्रं जघ्निवागं संजघ्निवागं संवृत्रमेन मेनं वृत्रं जघ्निवागं सं वृत्रं जघ्निवागं संजघ्निवागं संवृत्रं वृत्रं जघ्निवागं समग्निरग्निर्जघ्निवागं संवृत्रं वृत्रं जघ्निवागं समग्निः जग्निवागं समग्निरग्निर्जघ्निवागं संजघ्निवागं समग्निर्व्रतपतिर्व्रतपतिरग्निर्जघ्निवागं संजघ्निवागं समग्निर्व्रतपतिः अग्निर्व्रतपतिर्व्रतपतिरग्निरग्निर्व्रतपतिर्व्रतं व्रतं व्रतपतिरग्निरग्निर्व्रतपतिर्व्रतं व्रतपतिर्व्रतं व्रतं व्रतपतिर्व्रतपतिर्व्रतमा व्रतं व्रतपतिर्व्रतपतिर्व्रतमा व्रतपतिर्व्रतपतिः व्रतमा व्रतं व्रतमालम्भयति लम्भयत्या व्रतं व्रतमालम्भयते आलम्भयति लम्भयत्यालम्भयति ततस्ततो लम्भयत्यालम्भयति ततः लम्भयति ततो लम्भयति ततस्ततो लम्भयति लम्भयति ततोऽद्यधि ततो लम्भयति लम्भयति ततोऽधि ततोऽद्यधि ततस्ततोऽधि कामं काममधि ततस्ततोऽधि कामम्
అధికామం కామమధ్యధికామం యజేత యజేత కామమధ్యధికామం యజేత కామం యజేత యజేత కామం కామం యజేత యజేతే యజేత